श्रीगुरुभ्यो नमः। इदानीं महाभाष्ये तृतीयमाह्निकं वृद्धिरादैच् इति सूत्रं। तत्र इतः पूर्वं वृद्धिरादैच् इत्यत्र सूत्रं पठितं, तद्वत् उद्योतः अपि पठितः। इदानीं कुत्वं कस्मात् न भवति चोःकुः पदस्य इति एतदपि किञ्चित् पाठितं, पुनः व्याख्यानरोधेन पाठयामि। इदानीं चोःकुः इति एकं सूत्रं। चोः कुः इत्युक्ते चोः इति चवर्गस्य, कुः कवर्गः भवति। चवर्गस्य कवर्गः आदेशः भवति। इदं च सूत्रम् अष्टमाध्यायस्य द्वितीयपादस्य तत्र त्रिंशं सूत्रं विद्यते चोःकुः इति। चवर्गस्य कवर्गादेशः भवति झलिपरतः पदान्ते च इति विद्यते। एवञ्च पदान्ते, पदस्य अन्ते। इदानीं सूत्रं कथं विद्यते? सूत्रं कथं विद्यते इति चेत् वृद्धिरादैच् इति विद्यते। तर्हि वृद्धिः इति आदैच् इति एकं पदमिति उक्तम्। आदैच् इति पदं, पदस्य अन्ते कः विद्यते? आदैच् इति चकारः विद्यते। तर्हि तस्य कुत्वं कर्तव्यम्। अस्माभिः अन्यत्र जलमुच् इत्यत्र जलमुक् इति अस्माभिः दृष्टम्। अतः चोःकुः पदस्य, चवर्गस्य कवर्गादेशः भवति, पदस्य इत्युक्ते पदान्तस्य इति विद्यते। अतः अत्र कुत्वं कर्तव्यं किल? कथं वा कुत्वं विना पाणिनिः निर्दिशति इति प्रश्नः। अत्र प्रदीपः कैयटः वदति कुत्वं कस्मादिति। अनेकशक्तेः शब्दस्य शक्त्यवच्छेदेन संज्ञिनी विनियोगात् नित्यत्वाच्च सर्वसंज्ञानां लौकिकत्वात् आदैच्छब्दस्य अनुकरणशब्दत्वात् जातिशब्दत्वाद्वा शास्त्रप्राप्तिः अस्ति इति प्रश्नः। इत्युक्ते संक्षेपेण वस्तुतः तत् शास्त्रम् अवश्यं प्राप्नोति किल इति पृच्छति। तत्र कुशब्दः पंचसु वर्णेषु आसक्तरूपः वाचकत्वेन विनियुक्तः इति शब्दस्वरूपे प्रवृत्तिनिमित्ते भावप्रत्ययः इति सा तदपि त्यजामि अहं। तदनन्तरम् उद्योतः असाधुशब्दो च वस्तुतः समयः स्यात् इति अहं त्यजामि। यद् अत्यन्तम् आवश्यकं तदहं वदामि। असाधुशब्दोच्चारणे पाणिनेः अश्रद्धेयतापत्या तदुक्तपदानां साधुत्वं विचारयति। इदानीं किमर्थम् अयं विचारः प्रवृत्तः इति चेत् सः वदति, यदि पाणिनिः किमर्थम् आगतः, लोके जनाः तावत् साधुशब्दानामेव प्रयोगं कुर्वीरन् इति तदर्थमेव व्याकरणम् आरब्धं। परन्तु पाणिनिः स्वयमेव यदि असाधुशब्दम् उच्चारयेत् तर्हि कोऽपि पाणिनिव्याकरणस्य उपादानं न कुर्यात् कोऽपि। अतः आचार्यपाणिनिना तावत् वृद्धिरादैच् इति साधु उक्तं वा असाधु उक्तं वा इति विचारः। असाधुशब्दोच्चारणे पाणिनेः अश्रद्धेयतापत्या तदुक्तपदानां साधुत्वं विचारयति। भाष्ये कुत्वम् इत्यादि। ननु ऐच् शब्दस्य आदिरन्त्येन इत्यनेन कृत्रिमतया लौकिकवैदिकबहिर्भूतत्वेन कथं सुबादिशास्त्रप्राप्तिः? लौकिकत्वं च लोके अर्थबोधनाय प्रयुक्तशब्दत्वम् अत आह अनेक इति नित्यत्वाच्च इति चो हेतौ। यतः शब्दार्थसम्बन्धे नित्यत्वात् सर्वसंज्ञानां नित्यत्वात् अतः लौकिकत्वात् शास्त्रप्राप्तिः इत्यन्वयः। लोके अर्थान्तरे अप्रसिद्धानामपि संज्ञानां नित्यत्वम् इति प्राप्तिः इत्यन्वयः। लोके अर्थान्तरे अप्रसिद्धानामपि संज्ञानां नित्यत्वम् इति बोधयितुं सर्वशब्दः। ननु एवं वृद्धिरादिच् इत्यादीनां वैयर्थ्यम् अत आह शक्ति इति। शक्त्यवच्छेदः तत्सङ्कोचः, विनियोगः विशेषे नियमः, अभिमत अतिरिक्तार्थान्तरव्युदासाय च सः। परिसंख्यायां च अत्र शास्त्रे प्रायेण नियमव्यवहारः इति बोध्यम्। परिसंख्यायां च अत्र शास्त्रे प्रायेण नियमव्यवहारः। व्याकरणशास्त्रे नियमः इति पदं मीमांसायां तावत् विधिः अपूर्वविधिः इति अपूर्वविधिः इति अन्यः, नियमविधिः इति नियमः नाम अन्यः,
परिसंख्याविधिः इति परिसंख्याविधिः तावत् अन्यः। एवं मीमांसाशास्त्रे भेदः अस्ति, परन्तु व्याकरणशास्त्रे मीमांसायां तावत् परिसंख्या इति शब्देन यः उच्यते स एव अनेन उच्यते। एवञ्च अत्र नियमविधि इति व्याकरणे उक्ते परिसंख्यायाः यत् फलं तत् अत्र स्वीकर्तव्यं। परिसंख्यायां च अत्र शास्त्रे प्रायेण नियमव्यवहारः इति बोध्यं। यद्वा शक्त्यवच्छेदः शक्तिनिश्चयः शब्दार्थस्य अनवच्छेदे इत्यादौ अवच्छेद्यशब्दस्य तदर्थकत्वदर्शनात् फलरूपे हेतौ तृतीया विनियोगः उपदेशः इति बहु वदति, तत्सर्वम् अहं त्यजामि। इदानीं समाधानभाष्यम्। वस्तुतः तत्र चोक्कुः इति कुत्वं कर्तव्यं, परन्तु कुत्वं न कृतम्। अतः पाणिनिः वदति न चोक्कुः इति सूत्रं कदा भवति इत्युक्ते पदस्य एव भवति। पदस्य इत्युक्ते यदा पदसंज्ञा अस्ति तदानीमेव। इदानीं तावत् कुत्र कस्य वृद्धिरादैच् इति विद्यते किल, आदैच् इत्यस्य पदसंज्ञा नास्ति, अपि तु भसंज्ञा अस्ति। भत्वात् यदि भसंज्ञा तर्हि पदसंज्ञा न भवति, यदि पदसंज्ञा तर्हि भसंज्ञा न भवति। किं कारणम् इत्युक्ते पदसंज्ञा कदा भवति इति प्रश्ने सुप्तिगन्तं पदं स्वादिषु असर्वनामस्थाने इति। भसंज्ञा कदा भवति इत्युक्ते यचि भम् इति। एवं च भसंज्ञा तावत् अपवादसंज्ञा, पदसंज्ञायाः अपवादभूता। अतः यदि भसंज्ञा तर्हि पदसंज्ञा न भवति। अतः प्रकृते तावत् भसंज्ञा भत्वाद् वसंज्ञा अस्ति इति कारणात् वृद्धिरादेच् इत्यत्र चकारस्य चोः कुत्वं न भवति। ननु भसंज्ञा कथं भवति इति पृच्छति। तदर्थं वयति अयस्मयादीनि छन्दसि इति एकं सूत्रं वदति। एकं सूत्रम् अस्ति अयस्मयादीनि छन्दसि इति एकं सूत्रं वदति। तदहं पाठयामि। अयस्मयादीनि शब्दरूपाणि छन्दसि विषये साधूनि भवन्ति इति सूत्रस्य अर्थः। भ पदसंज्ञाधिकारे विधानात् तेन मुखेन साधुत्वम् अयस्मयादीनां विधीयते। अयस्मयं वर्म, अयस्मयादीनि पात्राणि, क्वचित् उभयमपि भवति। स सुष्ठुभा सर्क्वता गणेन पदत्वात् कुत्वं भत्वात् जस्त्वं न भवति। इदानीम् अस्मिन् प्रकरणे कस्मिन् प्रकरणे इत्युक्ते सुप्तिगन्तं पदं नः केसिति च स्वादिष्वसर्वनामस्थाने यचिभं तसोमत्वर्थे अयस्मयादीनि छन्दसि इति विद्यते। तत्र अयस्मयादिः इति कश्चन गणः, आकृतिगणः। तस्मिन् गणे ये शब्दाः पठिताः तेषां शब्दानां यथा प्रयोगं साधुत्वं भवति इति सूत्रस्य अर्थः। इत्युक्ते तेषु शब्देषु कदाचित् यदि पदसंज्ञा स्वीकर्तव्या तर्हि पदसंज्ञाकार्यं भवति, यदि भसंज्ञा भवति तर्हि भसंज्ञाप्रयुक्तकार्यं भवति। यत्र भसंज्ञा आवश्यकी विद्यते तत्र भसंज्ञा आश्रियते, पदसंज्ञा नाश्रियते। यत्र पदसंज्ञा आवश्यकी तत्र भसंज्ञा नाश्रियते। तदर्थम् इदं सूत्रम्। अयस्मयादीनि शब्दरूपाणि छन्दसि विषये साधूनि भवन्ति। भ पदसंज्ञाधिकारे विधानात्। इदं सूत्रं कुत्र पठितं? भसंज्ञाधिकारे पदसंज्ञाधिकारे पठितम् इति कारणात् तेन मुखेन साधुत्वम् अयस्मयादीनां विधीयते। इत्युक्ते भ पद संज्ञामुखेन एतेषां साधुत्वं,
अयस्मयं वर्म अयस्मयादीनि पात्राणि अयोमयम् इदानीं पश्यतु अयोमयम् इति स्यात् परन्तु तत्र किं कृतम् अयस्मयम् अयस्मयम् इति तर्हि का संज्ञा तत्र भसंज्ञा एव आश्रिता क्वचित् उभयमपि भवति क्वचित् इत्युक्ते पश्यतु ससृष्टुभा सर्क्वता गणेन पदत्वात् कुत्वं भत्वात् जस्त्वं न भवति सर्क्वता इति विद्यते तत्र किं पदत्वात् कुत्वं सुष्टुभा इति तत्र कुत्वमपि न भत्वात् जस्त्वमपि न इति तद् उदाहरति परं अयोमयं वर्म इति लोकप्रयोगे एवञ्च कः विषयः अयस्मयादीनि इति एकः अयस्मयादि इति एकः गणः तस्मिन् गणे ये शब्दाः पठिताः तेषां शब्दानां यथा प्रयोगं साधुत्वसम्पादनाय कदाचित् पदसंज्ञा आश्रयणीया कदाचित् भसंज्ञा आश्रयणीया इति अयस्मयादीनि छन्दसि इति एवम् अत्रापि वृद्धिरादैच् इति विद्यते किल तत्र चकारस्य कुत्वं कर्तव्यम् इति प्रश्नः चकारस्य कुत्वं कदा भवति पदसंज्ञायां सत्यामेव इदानीम् अयं वदति पदसंज्ञा नास्ति भसंज्ञा एव अस्ति भसंज्ञा केन सूत्रेण अयस्मयादीनि छन्दसि इति सूत्रेण परन्तु तत् सूत्रं छन्दोविषये एव किल भवति इति पृष्टे तदानीं वदति ननु सूत्राणि अपि तत्र छन्दस्सदृशानि एव इति वदति छन्दोवत् सूत्राणि भवन्ति इति छन्दसि यद्विहितं तत्सर्व सूत्राणामपि भवति तदनन्तरं यदि भसंज्ञा वृद्धिरादै जदेङ्गुणः इति जस्त्वमपि न प्राप्नोति तदनन्तरम् अन्यद् वदति न इदानीं सूत्रं विद्यते किल पृथक् पृथक् सूत्राणां पाठः तदनन्तरं संहितापाठः इति द्वयं विद्यते संहितापाठः इत्युक्ते सर्वेषामपि सूत्राणां सहैव पठनं वृद्धिरादै जदेङ्गुणः इति तावत् अनुस्यूततया सूत्राणां श्लोकवत् पद्यवत् पठनं तस्मिन् प्रयोगे वृद्धिरादै दजेङ्गुणः इति तत्र तावत् जस्त्वं विद्यते चोह्कुः तत्र किं विद्यते तत्र जस्त्वम् इत्युक्ते वृद्धिरादैच् इति चकारः विद्यते किल चकारस्य तावत् जस्त्वे कृते जलां जशोन्तु इति जस्त्वे कृते वृद्धिरादै जदेङ्गुणः इति तृतीयचकारः विद्यते तर्हि त्वया किमुक्तं वृद्धिरादैच् इत्यत्र कुत्वं नास्ति अतः तत्र भसंज्ञा इति उक्तं यदि भसंज्ञा तर्हि पदसंज्ञा न भवति यदि पदसंज्ञा न भवति तर्हि जस्त्वं न भवति परन्तु जस्त्वघटितं रूपं प्रयोगे दृश्यते वृद्धिरादै जदेङ्गुणः इति तर्हि जत्वसम्पादनाय वृद्धिरादै जदेङ्गुणः इत्यत्र श्रूयमान जस्त्वं तावत् साधयितुं तत्र अस्माभिः किं स्वीकर्तव्यं पदसंज्ञा तावत् आश्रयणीया वृद्धिरादैच् इत्यत्र तावत् कुत्वं निवारयितुं भसंज्ञा आवश्यकी तर्हि विरुद्धसंज्ञयोः कथम् एकस्मिन्नेव समावेशः इति पृच्छति यदि भसंज्ञा वृद्धिरादे जदेङ्गुणः इति जस्त्वमपि न प्राप्नोति तदानीं वदति न अयस्मयादीनि छन्दसि इत्यत्र प्रयोगबलात् भसंज्ञा पदसंज्ञा वा आश्रयणीया इति विद्यते यदि प्रयोगद्वयम् इष्टं तर्हि भसंज्ञा पदसंज्ञा इति एतदुभयमपि एकत्र एव अस्माभिः तत्तत् कार्यानुरोधेन अस्माभिः स्वीकर्तव्यम् उभयसंज्ञान्यपि छन्दांसि दृश्यन्ते तद्यथा ससुष्टुभा स ऋक्वता गणेन पदत्वात् कुत्वम् इदानीं ऋक्वता इति विद्यते ऋक् इति पदसंज्ञा अस्ति इति कारणात् कुत्वं कृतं यदि परन्तु ऋग्वता इति जस्त्वं स्यात् किल ऋग् प्रथमं तावत् ऋच् इति चकारस्य कुत्वं तर्हि ऋक्वता इति तदनन्तरं तावत् प्रथमककारस्य प्रथमककारस्य जस्त्वे कृते ऋग्वता इति स्यात् परन्तु ऋग्वता इति गकारः न कृतः किमर्थमिति प्रश्ने तत्र भसंज्ञा विद्यते अतः जस्त्वं नास्ति एवञ्च एकस्मिन्नेव प्रयोगे ऋक्वता इत्यत्र कुत्वं साधयितुं पदसंज्ञा आश्रीयते जस्त्वं तावत् निवारयितुं पदसंज्ञा न आश्रीयते भसंज्ञा आश्रीयते इति दृश्यते एवम् इहापि इत्युक्ते वृद्धिरादैच् इत्यत्रापि पदत्वात् जस्त्वं वृद्धिरादै जदेङ्गुणः इत्यत्र पदसंज्ञा विद्यते इति कारणात्
तत्र जस्त्वं क्रियते तर्हि वृद्धिरादै जदेङ्गुणः इति रूपं सिद्ध्यति। तदनन्तरं भसंज्ञा अस्ति इति कारणात् कुत्वं न भवति, अत एव वृद्धिरादैच्छि इत्येव श्रूयते। तत्र जलमुच्छि इति जलमुक् इतिवत् वृद्धिरादैक् इति न श्रूयते इति एवं रीत्या समाधानम्। एतावता अयं विचारः समाप्तः। अस्य तावत् सूत्रस्वरूपसाधनाधिकरणम् इति नाम। इत्युक्ते सूत्रस्य स्वरूपं साधयति इदम् अधिकरणम्। अधिकरणं नाम तत्र यत्र विचारः क्रियते सः अधिकरणमिति सामान्यतया स्वीकुरु। उभयपक्षस्वरूप तद्भावितपक्षदूषणवाक्यं। किं पुनरिदं तद्भावितग्रहणं वृद्धिः इत्येवं ये आकार ऐकार औकाराः भाव्यन्ते तेषां ग्रहणम् आहोस्वित् आदैच् मात्रस्य। इदानीम् अन्यः प्रश्नः, वृद्धिरादैच् इति विद्यते किल, सूत्रस्य कः अर्थः? आ ऐ औ इति एतेषां त्रयाणां वृद्धिः इति संज्ञा इति उच्यते किल। मम संशयः, अन्यत्र सूत्रे वृद्धिशब्द उच्चारणपूर्वकं यदि आकार ऐकार औकाराः विधीयन्ते तर्हि तेषामेव आकार ऐकार औकाराणां वृद्धिः इति नाम इति स्वीकर्तव्यं वा, अथवा सामान्यतया सर्वेषामपि आकाराणां सर्वेषामपि एकार ऐकाराणां सामान्यतया वृद्धिः इति संज्ञा अस्ति वा इति संशयः। अर्थात् पाणिनिः यदा तावत् वृद्धिशब्दम् उच्चारयति, वृद्धिशब्द उच्चारणपूर्वकं किञ्चित् निर्दिशति, तदानीमेव आकार ऐकार औकाराणां ग्रहणं तेषामेव वृद्धिः इति संज्ञा इति अर्थः वा। अस्य पक्षस्य तद्भावितपक्षः इति नाम। भावितः नाम विहितः। तत् इत्युक्ते तेन, तेन इत्युक्ते वृद्धि इति शब्देन, वृद्धि इति शब्द उच्चारणपूर्वकं यः विहितः सः तद्भावितः इत्युच्यते। तद्वदत् किं पुनरिदं तद्भावितग्रहणम्। इदं ग्रहणम् इत्युक्ते आदैच्छित्य इति ग्रहणं, तद्भावितग्रहणं, तद्भावितस्य ग्रहणं। तद्भावितस्य ग्रहणं नाम व्याकरणसूत्रे कुत्रापि वृद्धिशब्द उच्चारणेन यः विहितः तस्य एव ग्रहणं वा। वृद्धिरित्येवं ये आकार ईकार औकाराः भाव्यन्ते तेषां ग्रहणम् आहोस्वित् ऐच् मात्रस्य इति। किञ्चातः ननु अत्र कः विशेषः विद्यते? किमर्थमेवं पृच्छसि? यदि तद्भावितग्रहणं शालीयः मालीयः इति वृद्धलक्षणः चः न प्राप्नोति, आम्रमयं शालमयं वृद्धिलक्षणः मयट् न प्राप्नोति, आम्रगुप्तायनिः शालुगुप्तायनिः इति वृद्धिलक्षणः पिञ्जनं प्राप्नोति, सः वदति पश्यतु इदानीं तत्र वृद्धम् इति एका संज्ञा। कस्य इत्युक्ते वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति सूत्रम्। यस्य पदस्य आदौ तावत् वृद्धिः अस्ति तत्पदं वृद्धम् इति नाम। उदाहरणं शाला इति पदम् अस्ति। शाला इत्यत्र आकारः वृद्धिः अस्ति। एवञ्च शाला इति वृद्धं पदं, माला इति वृद्धं पदं, शाला माला इति आम्र इति तावत् वृद्धम् आकारः अस्ति। तदनन्तरम् एवमस्ति वृद्धिर्यस्याचामादिस्तद्वृद्धम्। तत्र सूत्रे यस्य आचामादिः वृद्धिः तत् वृद्धम् इति विद्यते किल। तत्र वृद्धिः इति शब्दः अस्ति। तर्हि विहितः यः वर्णः स एव ग्राह्यः अथवा स्वभावतः विद्यमानः ग्राह्यः। इत्युक्ते पश्यतु, शाला इति शब्दः शब्दे स्वतः एव आकारः अस्ति। पूर्वं तावत् ह्रस्वाकारः आसीत्, तदनन्तरं तावत् वृद्धिः आत्वं कृतम् इति एतत् सर्वं न, स्वतः एव शाला इत्यत्र आकारः अस्ति। माला इत्यत्र स्वतः एव आकारः अस्ति। आम्र इत्यत्र स्वतः एव आकारः अस्ति। यदा वृद्धिरादेच् इति सूत्रे आ ऐ औ शब्देन विहितानाम् आकार ऐकार औकाराणामेव ग्रहणं, तर्हि आम्र माला शाला इत्यत्र आकाराः विहिताः न, अपि तु स्वतः एव सन्ति इति कारणात् वृद्धिशब्देन एतेषां ग्रहणं न भवति। यदि वृद्धिशब्देन एतेषां ग्रहणं न भवति तर्हि शाला माला आम्र इत्येतत् त्रितयं तावत् वृद्धं न भवति, वृद्धसंज्ञकं न भवति। यदि वृद्धसंज्ञा नास्ति तर्हि वृद्धसंज्ञाप्रयुक्तकार्यमपि न भवेत्। वृद्धसंज्ञाप्रयुक्तं कार्यं किम् इत्युक्ते शालीयः मालीयः इति वृद्धाच्छः इति वृद्धलक्षणः छः प्रत्ययः, सः न भवति। किं कारणं? शाला इत्यत्र आकारः वृद्धिः नास्ति इति कारणात् वृद्धसंज्ञा न भवेत्। तदनन्तरम् आम्रमयं शालमयम् इति अस्ति।
तत्र तावत् वृद्धलक्षणः मयट् प्रत्ययः, मयट् प्रत्ययः अपि न भवति। आम्रमयम् इति मयट्, तदनन्तरं शालमयम् इति मयट्, तदुभयं न भवति। किं कारणम्? अस्य वृद्धिः इति संज्ञा न भवति इति कारणात्। आम्रगुप्तायनिः शालगुप्तायनिः इति अस्ति, तत्रापि एवमेव वृद्धिलक्षणः फिञ् न प्राप्नोति, तत्र फिञ् प्रत्ययः। अतः तद्भावितग्रहणं वा अतद्भावितग्रहणं वा इति विचारः अत्र भवति। श्रीगुरुभ्यो नमः। श्रीगुरुभ्यो नमः। सर